दशकम् 81 नारायणाखिलगुरु भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द श्रीहरये नमः। स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहं पार्थप्रीत्यै पुनरपि मना गास्तितो हस्तिपुर्यां शक्रप्रस्थां पुरमपि विभो संविधायागतो भूः। भद्रां भद्रां भवतवरजां कौरवेणात्यमानां त्वद्वाचाताम् अमृतगुहणाम् अस्करीशक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। तत्र क्रीडन्नपि च यमुना कूलदृष्टां गृहीत्वा तां कालिन्दीं नगरमगमत् काण्डवप्रीणताग्निः प्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्धामवन्धीम्। सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सप्ताभि च वृषवरान् सप्तमूर्तेर्निमेषात् भद्रां नाम प्रददुरतते देवसंदर्तनाद्यात् तत्सोदर्यां वरद भवतत् सापि पैतृष्वसेयी। पार्थ्याद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा शपरमवृता लक्ष्मणामद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रूषोत्वं सुरपतिगिरा भौमदुश्चेष्टितानि। स्मृतायातं पक्षी प्रवरमतिरुडस्त्वमगमो वहन्नङ्गे भामामुपवनमिव रातिभवनं विभिन्दन् दुर्गानि त्रिटितपृतना शोणितरसै पुरं तावत् प्राग्ज्योतिषम् अकुरुता शोणितपुरम्। मुरत्स्वां पञ्चास्यो जलधिवनमद्यादुतपतत् सचक्रे चक्रेण प्रदलितशिरा मंशुभवता चतुर्धन्तैर्धन्ता बलपतिबृन्दानसमरं रतारङ्गेन चित्वा नरकमकरोस्तीर्णनरकम्। स्तुतो भूम्या राज्यं सपति भगदत्तेस्य तनये कजञ्चैकं दत्त्वा प्रजिगयितना गान्निजपुरीं कलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलम्। भौमापाहृतकुण्डलं ददति तेर्धातुं प्रियाथो दिवं शक्राद्यैर्महितः समं दयितयाद्युस्त्रीषु दत्तक्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमत् तत्तुं श्रीमदतोष ईदृश इति भाग्यातुमेवाकृता। कल्पद्रुं सत्यभामा भवनभुवि सृजन्
व्यष्टसाहस्रयोषात् स्वीकृत्य प्रत्यगारं विहितबहुवपुस् लालयन् केलिपे भेदैः आचार्या नारदालोकित विविधगते तत्र तत्रापि गेहे भूय सर्वासु कुर्वन् दशतनयान् पाहि वातालयेश। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द।